तथा सर्वत्र गोविन्दनामसङ्कीर्तनं கோவிந்தா கோவிந்தா. தசகம் 89, விருக்காசுரனின் வரலாறு. ரமா ஜானே ஜானே ரமா ஜானே ஜானே யதிஹ யதிஹ தவ தவ பக்தேஷு விபவோ பக்தேஷு விபவோ ந சத்யः சம்பத்யக ந சத்யः சம்பத்யக ததிக ததிக மதக்ருத் வாதசமினாம் மதக்ருத்வாதசமினாம் பிரசாந்திம் பிரசாந்திம் कृत्वैव कृत्वैव प्रदिशसि प्रदिशसि ततः काममखिलं ततः काममखिलं प्रशान्तेषु प्रशान्तेषु क्षिप्रं क्षिप्रं न खलु भवति ये च्युतिकथा न खलु भवति ये च्युतिकथा. रमा जाने जाने यदिह तव भक्तेषु विभवो न सत्यः सम्पद्यः तदिह मदकृत्वातशमिनां प्रशान्तिं कृत्वैव प्रदिशसि ततः काममखिलं प्रशान्तेषु क्षिप्रं न खलु भवति ये च्युतिकथा. सत्यप्रसादरुषितान् सत्यप्रसादरुषितान् विधिसङ्करादीन् विधिसङ्करादीन् केचित् विभो निजगुणानु भजन्तः गुणं भजन्तः भ्रष्टा भवन्ति पदकष्टं पदकष्टम् अदीर्घदृष्ट्या अदीर्घदृष्ट्या स्पष्टं स्पष्टं वृकासुर वृकासुर उदाहरणं किलास्मिन् उदाहरणं किलास्मिन्. सत्यप्रसादरुषितान् विधिशङ्करादीन् केचित् विपो निजगुणानुगुणं भजन्तः भ्रष्टा भवन्ति पदकष्टमदीर्घदृष्ट्या स्पष्टं वृकासुर उदाहरणं किलास्मिन्. शकुनिनिजः सतु नारदमेकदा नारदमेकदा त्वरितदोषम् अपृच्छत अपृच्छतधीश्वरम् धीश्वरम् अपृच्छतधीश्वरम् सचतिदेश गिरीशमुपासितुं गिरीशमुपासितुं न धुभवन्तम् अभन्तुमसाधुषु अपन्तुमसाधुषु. शकुनिजः स तु नारदमेकथा त्वरितदोषमपृच्छतदीश्वरं सचतिदेश गिरीशमुपासितुं न तु भवन्तमभन्तुमसाधुषु. तपस्तब्ध्वा घोरं घोरं सकलु सकलु कुपितः सप्तमदिने कुपितः सप्तमदिने शिरश्चित्वा सत्यः शिरश्चित्वा सत्यः पुरहर पुरहर मुपस्थाप्य पुरतः मुपस्थाप्य पुरतः अतिक्षुद्रं रौद्रम् अतिक्षुद्रं रौद्रं शिरसि शिरसि करतानेन नितनं करतानेन नितनं जगन्नाथाद्वौरे जगन्नाथाद्वौरे भवति भवति विमुखानां। विमुखानां क्वशुपतिः तपस्तप्त्वा घोरं सकलु कुपितः सप्तमदिने शिरच्छित्वा सत्यः पुरहरमुपस्थाप्य पुरतः अतिक्षुद्रं रौद्रं शिरसि करतानेन नितनं जगन्नाथद्वव्रे भवति विमुखानां कशुपतिः। मोक्तारं बन्धमुक्तो हरिणपतिरिव प्राद्रवत् सोदरुद्रं दैत्याद्भीत्या स्मदेवो दिशि वलते पृष्ठतो दत्तदृष्टिः दूष्णीके सर्वलोके तव पतमति रोक्ष्यन्तमुद्वीक्ष्य सर्वं दूरादे वाक्रदस्त्वं पटुवटु वपुषा दस्तिषे दानवाय मोक्तारं बन्धमुक्तो हरिणपतिरिव प्रार्त्रवत् सोदरुद्रं दैत्याद्भीत्या स्मदेवो दिशि दिशि वलते पृष्ठतो दत्तदृष्टिः दूष्णीके सर्वलोके तव पतमति रोक्ष्यन्तमुद्वीक्ष्य सर्वं दूरादे वाक्रदस्त्वं पटुवटु वपुषा दस्तिषे दानवाय। भद्रं ते शाकुनेय प्रमसि किमतु नात्वं पिशाचस्य वाचा सन्देहः चेन्मधुक्तौ तव किमु न करो शङ्गुली मङ्गमौलौ इत्थं त्वद्वाक्यमूढः शिरसि कृतकरः सोपदच्छिन्नपादं बृंसोह्येवं परोपासि तुरपि चकतिः शूलिनोऽभि त्वमेव भद्रं देशाकुनेय प्रमसि किमतु न त्वं पिशाचस्य वाचा सन्देहश्चेन्मदुक्तौ तव किमु न करो शङ्गुली मङ्गमौलौ इत्थं तद्वाक्यमूढः शिरसि कृतकरः शोभदच्छिन्नपादं ब्रंशोह्येवं परोपासि तुरपि शकतिः शूलिनो वित्वमेव ब्रंशोह्येवं परोपासि तुरपि शकतिः शूलिनोऽभित्वमेव। पृकुं किल सरस्वती निकटवासिनस्तापसाः त्रिमूर्तिषु समादिशन् नतिकसत्त्वतां वेदितुम् अयं पुनरनातर तुदितरोषेभितौ हरेऽपि च जिहिंसिषौ। जिहिंसिषौ गिरिजया गिरिजया त्रिधे त्वामगात् त्रिधे त्वामगात् भृगुं किल सरस्वती निकटवासिनस्तापसाः त्रिमूर्तिषु समादिशन् नदिगसत्त्वताम्बेतितुम् अयं पुनरनातरा तुदितरुत्तरोषेवितौ हरेऽपि च जिहिंसिषौ गिरिजयात्रिते त्वामघात्। शुब्दं रमाङ्गभुवि पङ्कजलोचनं त्वां विप्रे विनिघ्नति पथेन मुदोत्थितस्त्वं सर्वं क्षमस्व मुनिवर्य भवेत्सता मे त्वत्पाद चिह्नमिह भूषणमित्यवाति शुब्दं रमाङ्गभुवि पङ्कजलोचनं त्वां विप्रे विनिघ्नति पथेन मुदोत्थितस्त्वं सर्वं क्षमस्व मुनिवर्य भवेत्सता मे त्वत्पादचिह्नमिह भूषणमित्यवातीः। निश्चित्य ते च सुदृढं त्वयि बत्तभावाः सारस्वता मुनिवरा तदिरे विमोक्षं त्वामेवमच्युत पुनश्च्युति दोषहीनं सत्त्वोच्चयैक तनुमेव वयं भजामः। निश्चित्य देश सुदृढं त्वयि बत्तभावाः सारस्वता मुनिवरा तदिरे विमोक्षं त्वामेवमच्युत पुनश्च्युतिदोषहीनं सत्त्वोच्चयैकतनुमेव वयं भजामः। जगत्सृष्ट्यादौ त्वां निगमनिवहैः वन्दिभिरिव स्तुतं विष्णो सचेत् परमरसनिः त्वयितवपुषं परात्मानं भूमन् पशुभवनिता भाग्यनिवहं परितापशान्त्यै पवनपुरवासिन् परिभजे। जगत्सृष्ट्यादौ त्वां निगमनिवहैर्वन्दिभिरिव स्तुतं विष्णो सचेत् परमरसनिः त्वयितवपुषं परात्मानं भूमन् पशुपवनिता भाग्यनिवहं परितापशान्त्यै पवनपुरवासिन् परिभजे। श्रीहरये नमः। You.